अमरकोशः मणिङ्गानुशासनं प्रथमं काण्डम् यस्य ज्ञानदया सिन्धो लघासस्यानघा गुणाः सेवितामक्षयो धीरासश्रियै चामृताय च समाहत्यानि तन्त्राणि संक्षिप्तै प्रतिसंस्कृतैः सम्पूर्णमुच्यते वर्गैर्नामलिङ्गानुशासनम् प्रायशोरूपभेदेन साकचर्याचि कुत्रचित् स्त्रीपुं नपुंसकं ज्ञेयं तद्विशेष विधे क्वचित् भेदाख्यानाय न द्वन्द्वो नैकशेषोऽनुसङ्करः कृतोऽत्र भिन्नलिङ्गानामनुक्तानां प्रमादते त्रिलिङ्ग्यां त्रिश्रुतिपदं मिथुने तु द्वयोरिति निषिद्धलिङ्गं स्वरार्थं त्वन्पादासि न पूर्वभाक् अथ स्वर्गवर्गः स्वरव्ययं स्वर्गणाकदिति मदृदशालयाः सुरलोको द्यौदिवौ द्वे स्त्रियां क्लीमेतिविष्टपम् अमरानिज्वरा देवा सुदृशा विभुधा सुराः सुपर्वाणः सुमनसस्त्रिवेशादिवपसः आदितेयादिविशदो लेखादितिनन्दनाः आदित्यमारुभवो स्वप्नामर्त्यामृतान्तसः बर्हिर्मुखा गुरुभुजो गीर्वाणादानवालयः वृन्दारकादैवदानि पुंसि वा देवता स्त्रियाम् आदित्यविश्वसुवस्तुषिता भास्वरानिलाः महाराजिकसाद्याश्च रुद्राश्च गणदेवताः विद्याधराक्षरोक्षो गन्धर्वकिन्नराः पिशाचो वैश्यकस्तिद्धो भूतानि देवयोनयः असुरादैत्यदैते तनुजेन्द्रादिता नवाः शुक्रशिष्यादिसुताः पूर्वदेवासुरद्विषः सर्वज्ञसुगतो बुद्धो धर्मराजस्तदा गतः समन्तभद्रो भगवान् नारजिल्लोपचिज्जिनः षडभिज्ञो दशपलो अद्वयादिविनायकः मुनीन्द्रश्रीगणश्रास्ता मुनिःशाक्य मुनिस्तुयः शाकिसिंहः सर्वार्थसिद्धश्चौद्धो दरिश्रसः गौतमश्चार्गवन्तुष्टमायादेवी सुदर्शितः ब्रह्माद्भुः सुरज्येष्ठः परमे श्रीपितामहः हिरण्यगर्भो लोकेशः स्वयं भूषितराननः धाता द्वयो नेत्रहीना विरिञ्चिः कमलासनः षष्ठा प्रजापतिर्वेदा विधाता विश्वसग्विधिः नापि जन्मा निजः पूर्वनिधनः कमलोद्भवः तदानन्दो रजमूर्तिः सत्यको हंसवाहनः विष्णुर्नारायणः कृष्णो वैकुण्ठो विष्टरश्रवाः दामोदरो हृषीकेशो केशवो माधवः स्वभूः दैत्यारिपुण्डरीकाक्षो गोविन्दो गरुडध्वजः पीताम्बरोचितशाङ्गी विश्वक्सेनो जनार्दनः उपेन्द्रेन्द्रावरदश्चक्रवाणिश्चतुर्भुजः पद्मनाभो हरिपुर्वासुदेवः त्रिविक्रमः देवकीनन्दनशौमि श्रीपतिः पुरुषोत्तमः पणमाली वलैपुंसी कंसारातिरसोक्षजः विश्वम्भरः कैतभजद्विधुः श्रीवत्सलाञ्चनः पुराणपुरुषो यज्ञपुरुषो नरकान्तकः नरशायी ईश्वरूपो मुन्दो मुरमर्दनः वसुदेवो जिजनकस्त एव नगदुन्धुभिः बलभद्रः प्रणम्भग्नो बलदेवोचिताजः रेवतीरमनोरामो कामबालो हलायुधः नीलाम्बरो रौहिणेयश्चालाङ्कों सलीहलिः सङ्कर्षणस्सीरपाणिः कालिन्दी भेदनो बलः मदनो मन्मथोमारो वद्युम्नो मीनकेतनः कन्दर्पोदर्पकोणङ्गः कामः पञ्चशरस्मरः शम्बराय मनसि च कुसुमे स्वरणन्यजः पुष्पतन्वातिपतिर्मकरध्वजात्मभूः अरविन्दमशोकं च जूतं च नवमल्लिका नीलोत्फलं च पञ्चैते पञ्चबाणस्य सायकाः उन्मोदनस्तापनश्च शोषणस्तम्बणस्तथा सम्मोहनश्च कामश्च पञ्चबाणाः प्रकीर्तिताः ब्रह्मसूरुषकेतुस्य अनिरुद्ध उषापतिः लक्ष्मीः पद्मालया पद्मा कमला श्रीहरिप्रिया इन्दिरालोकमाता मा क्षीरोत्तनया रमा इन्दिरालोकमाता मा नमा मङ्गलदेवता भार्गवीलोकजननि क्षीरसागरकन्यका शङ्को लक्ष्मीवते पाणिजन्यश्चक्रं सुलक्षणं कौमोदकी गलागद्गोनन्दकः कौस्तुभो मणिः चावश्यार्मं मुरारेस्तु श्रीवत्सोराञ्जनं स्मृतम् अश्वार्थशैव सुग्रीवमेघपुष्पबलाहगाः सारसिद्धार्को मन्त्रि शुद्धवश्चामुजो वदः शिवशूलीमहेश्वरः ईश्वरश्चन्द्रशङ्गशेखरः भूतेशः खण्डपरशु गिरीशो गिरीशो मृदः मृत्युञ्जयः प्रत्युवासः पिनाकी भ्रमसादिवः उग्रः कपर्दी श्रीकण्ठः श्रुतिकण्ठः कपालभृत् वामदेव महादेव विरूपाक्षशिलोचनः कृशामरेता सर्वज्ञ दूषटिण्डीलोहितः हरस्मरः हरोभर्गस्त्यम्बकस्त्रिपुरान्तकः गङ्गाहरोदकरिभुः कृतध्वंसीवृषध्वजः व्योमकेशो भवो भीमस्थानो रुद्र उमापतिः अहिर्भुज्ञोश्च मूर्तिश्च गदारिश्च महानटः कपर्दो सुचिताजोटफिनाको जगवन्धनुः प्रमथाश्च पारिषदा ब्राह्मी इत्याद्यास्तु मातरः ब्राह्मी माहेश्वरी चैव कौमारी वैष्णवी तथा वाराही च तथेन्द्राणि चामुण्डा सप्तमातरः विभूतिर् तिरैश्वर्यमणिमाहि गमश्वथा अणिमाहिमा चैव कणिमा महिमा तथा
कामिमीषित्वमुषित्वं चाष्टसिद्धयः उमापात्यायनी गौरी कामी हैभवतेष्पवी शिवा भवानी रुद्राणि सर्वाणि सर्वमङ्गला अपर्णा पार्वती दुर्गा मृडानी चण्डिकाम्बिका आर्या लक्षायिनी चैव गिरिचा गिरिजा मेनकात्मजा कर्ममोटी तुजा मुण्डा सर्वमुण्डा सुचर्चिका विनायको विघ्नराज द्वैमात्र गणाधिपाः अप्ये गदन्त हे रम्भ रम्भोसुर गजाननाः कार्तिकेयो महाशयन षडजन्म षडाननः वकार्तिक पार्वती पार्वती। नन्दस्कन्द किमाचार्य वदतु। पार्वती नंदन स्कंद सेनानी अग्नि भूर्गुह बाहुलेयस्तारे का जिद्विशाख शिखिवाहन सान्वात्र शक्तिधर कुमार कवंजधारण श्रृंगी भृंगी रिस्तुंडी नंदिको नंदिकेश्वर इंद्रो मरुद्वान भ्रौज पाकशासन वृद्धश्रवासुरासीन पुरहूत पुरंदर विष्णुर्लेक शभशक्र पदमन्यो दिवस्पति सूत्राणुगोत्र भिद्वज्री वासवो वृत्रः वृषा वास्तोस्पति श्वसरिहि वास्तोस्पति सुरपतिहि बलाराधि बलाराधि शचीपतिहि जम्बवेधि हरिहयः स्वारानौ चिसूदनः संग्रन्दनो दुष्ट्यवनः सुराशान् मेघवाहनः आखण्डल सहस्राशः उपस्तास्तस्य दुःप्रिया पुनरेकवारं पुनो वदतु। पुनरेकवारं। आखण्डल सहस्राशः रुभुस्तास्त रुभुक्षास्तस्य तु प्रिया पुनरेकवारं। आखण्डल सहस्राक्षः रुभुक्षास्तस्य तु प्रिया पुनो एतत् पर्यन्तम् इदानीं अभवत् वा? न आचार्य इदानीं वयं टुडे वी शुड टेल दिस आई राइट ऑल दिस कैन यू टेल द गजेंद्र स्टोरी एकः राजा आसीत् सः एकः दिनं सः पूजा करोति स्म तत्समयम् अगस्त्यः आगतवान् राजा राजस्य अहङ्कारम् आसीत् अतः अगस्त्यः राजान् शापं दत्तवान् त्वं गजं भू त्वं गजं भव इति गजः भव। त्वं गज भव इति तदनन्तरम् एकः हू हू इति एकः गन्धर्वः आसीत् एकः दिनं सः जले आसीत् सः एकं ऋषयोः पादं गृहीतवान् सः तदृषिः त्वं मकरं भव इति मकरः भव इति शापं दत्तवान् एकदिनं गजेन्द्रः तस्य बान्धवाः सह बान्धवैः सह नदी तडागं गतवन्तः तत्र एकः मकरः आसीत् तद्मकरः गजेन्द्रस्य पादं गृह्णीतवान् गजेन्द्रः प्रयत्नं कृतवान् गजेन्द्रः सः बान्धवः प्रयत्नं कृतवान् ततः परं सहस्रवर्षानन्तरं सः गजेन्द्रः आदिमूलमे इति विष्णुं आदिमूलमे इति अवदत् प्रार्थनां भक्त्या प्रार्थनाम् आदि आदिमूलमे इति प्रार्थनां कृतवान् भक्त्या प्रार्थनां कृत्वा प्रार्थनां कृतवान् ततः परं श्रीमन्नारायणः वरुणवाहने वेगेन आगतवान् सः चक्रेण सुदर्शन चक्रेण
सुदर्शनचक्रेण मकरं वधं कृतवान्। ततः परं मकरः पुनः पुनः गन्धर्वः अभवत्। पुनः गन्धर्वः गजस्य किम् अभवत्? गजः राजा अभवत्। राजा अभवत् वा? मोक्षं प्राप्तवान् वा? सः ऐ नो ओन्लि हि प्रेड् गाड्। मोक्षं प्राप्तवान् गजः अपि मोक्षं प्राप्तवान्। गन्धर्वः अपि प्रायः मोक्षमेव प्राप्तवान्। पुनः सः किमर्थं सः गन्धर्वः भवति किल? भगवद्दर्शनम् अभवत् तस्य, अतः सः मोक्षमेव प्राप्तवान् प्रायः। अस्तु, सम्यक् अस्ति। अग्रिम श्वः पुनः अग्रे पठामः। श्वः कां कथां वक्तुमिच्छति? इत्युक्ते टुमारो यु विल् टेल् इन् इङ्ग्लिष् नो स्टोरि वाट् एल्स् इस् रिमेनिङ्ग् फ्रम् दट् कृष्ण स्टोरीस् आर् विष्णु स्टोरीस्? We can try Ganesha story. Ganesha, how Parvati Devi created a murti of Ganesha, how Ishwara he fought with Ishwara, all that story you can tell. Samapayamaha. Shanti mantram vadati va? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखः भवेत्। ॐ शान्ति शान्ति शान्तिः। अस्तु, श्वः मेलिष्यामः।